హరి ఓం. శ్రీమన్నారాయణీయము 76వ దశకము. ఉద్ధవుని దౌత్యము. గత్వా సాందీపనిమథ చతుషష్టిమాత్రైరహోభిః సర్వజ్ఞస్త్వం సహ ముసలినా సర్వవిద్యా గృహీత్వా పుత్రం నష్టం యమనిలయ నాదాహృతం దక్షిణార్థం దత్వా తస్మై నిజపురమగా నాదయన్ పాంచజన్యం గత్వా సాందీపనిమథ చతుషష్టిమాత్రైరహోభిః సర్వజ్ఞస్త్వం సహ ముసలినా సర్వవిద్యా గృహీత్వా పుత్రం నష్టం యమనిలయ నాదాహృతం దక్షిణార్థం దత్వా తస్మై నిజపురమగా నాదయన్ పాంచజన్యం స్మృత్వా పశుపశుదృశః ప్రేమభారప్రణున్నాః కారుణ్యేన త్వమపి వివశః ప్రాహిణో రుద్ధవం తం కిం చాముష్మై పరమసుహృదే సుహృదే భక్తవర్యాయ తాసాం భక్త్యుద్రేకం సకలభువనే దుర్లభం దర్శయిష్యన్ స్మృత్వా పశుపశుదృశః ప్రేమభారప్రణున్నాః కారుణ్యేన త్వమపి వివశః ప్రాహిణో రుద్ధవం తం కిం చాముష్మై పరమసుహృదే భక్తవర్యాయ తాసాం భక్త్యుద్రేకం సకలభువనే దుర్లభం దర్శయిష్యన్ త్వన్మాహాత్మ్య ప్రధిమపి సునం గోకులం ప్రాప్య సాయం त्वद्वार्ताभिर्बहुशः రమయామాస నందం యశోదాం ప్రాతర్దృష్ట్వా మణిమయరథం శంకితాః పంకజాక్ష్యః శ్రుత్వా ప్రాప్తం భవదనుచరం త్యక్తకార్యాः సమీయుః త్వన్మాహాత్మ్య ప్రధిమపి శూనం గోకులం ప్రాప్య సాయం त्वद्वार्ताभिर्बहुशः रमयामास नन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्याः समीयुः दृष्ट्वा चैनं
दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामं त्वदुपमला स्वदेशाभूषाभिरामं स्मृत्वा स्मृत्वा तव स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि विलसतान्युच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनर्गद्गदां वाचमूचुः गद्गदां वाचमूचुः सौजन्यादीन् निजपरभिदामप्यलं विस्मरन्त्यः दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनर्गद्गदां वाचमूचुः सौजन्यादीन् निजपरभिदामप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नाथ पायाः आश्लेषाणाममृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तकावा श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नाथ पायाः आश्लेषाणाममृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तकावा रासक्रीडालुलितललितं विश्लधत् केशपाशं मन्दोद्भिन्नश्रमजलकणं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाद्भुवनमदन त्वत्प्रियास्त्वां विलेपुः रासक्रीडालुलितललितं विश्लधत् केशपाशं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाद्भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं
विवसवचनैराकुला एवं वचनैराकुला एवं प्रायैर्विवस वचनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् शोधविज्ञानगर्भैः भूयस्ताभिर्मुदित मतिभिस्त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि एवं प्रायैर्विवसवचनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् शोधविज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिस्त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि त्वत्प्रोद्गानै सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मिथस्सैव चोत्स्वापलापाः चेष्टाः प्रायस्त्वदनुकृत यस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयम् त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मिथस्सैव चोत्स्वापलापाः चेष्टाः प्रायस्त्वदनुकृत यस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयम् राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखि त्वत्प्रियो निर्जने मां इत्थं वादैररमयदयम् दयम् त्वत्प्रियामुत्पलाक्षी राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखि
त्वत्प्रियो निर्जने मां इत्थं वादैररमयदयं त्वत्प्रियामुत्पलाक्षीं येष्यामिद्रागनुपगमनम् एष्यामिद्रागनुपगमनं केवलं कार्यभारात् केवलं कार्यभारात् विश्लेषेऽपि स्मरण विश्लेषेऽपि स्मरण दृढता सम्भवान् मास्तु खेदः दृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः सङ्गमो वा वियोगः तुल्यो वः स्यादिति तुल्यो वः स्यादिति तव गिरा सोकरो निर्व्यथास्ताः तव गिरा सोकरो निर्व्यधास्ताः येष्यामिद्रागनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वः स्यादिति तव गिरा सोकरो निर्व्यथास्ताः एवं भक्तिः सकलभुवने एवं भक्ति सकलभुवने नेक्षिता न श्रुता वा नेक्षिताना श्रुता वा किं शास्त्रौघैः किमिह किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतम् इत्यानन्दाकुलमुपगतं गोकुलादुद्धवं तं गोकुलादुद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामामयौघात् पाहि मामामयौघात् एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते పాహి మామామయౌఘాత్. ఉద్ధవుని దౌత్యము అను 76వ దశకము సమాప్తము. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీనారాయణ నారాయణ గోవింద. హరి ఓం.